श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्थलितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। मानत्वं भगवन्मतस्य महतः पुंसस्तथा निर्णयस्तिस्रसिद्धया आत्मसंविलगिता अखिलाधीशानतत्त्वाश्रयाः गीतार्थस्य च संग्रहस्तुतियुगं श्रीश्रीशयोरित्यमून्युद्ग्रन्थाननुसन्दधे यतिपतिः तं यामुनेयं नुमः। श्रीमद्वेङ्कटनाथेन यथाभाष्यं विधीयते भगवद्यामुनेयोक्तगीतासंग्रहलक्षणम्। स्वधर्मज्ञानवैराग्यसाध्यभक्त्येकगोचरः नारायणः परं ब्रह्म गीताशास्त्रे समीरितः प्रधानपुरुषव्यक्तसर्वेश्वरविवेचनं कर्मधीर्भक्तिरित्यादिः पूर्वशेषोऽन्तिमोदितः। प्रधानपुरुषव्यक्तसर्वेश्वरविवेचनं कर्मधीर्भक्तिरित्यादिः पूर्वशेषोऽन्तिमोदितः। अस्थानस्नेहकारुण्यधर्माधर्मधिया कुलम्बार्थं प्रपन्नमुद्दिश्य शास्त्रावतरणं कृतम्। आसक्त्या नित्यात्मसङ्गकर्मेह गोचरा साङ्ख्ययोगधीः द्वितीये स्थितधीलक्ष्या प्रोक्ता तन्मोहशान्तये। यत्पदाम्भोरुहध्यानविध्वस्ता शेषकल्मषा वस्तुतामुपयातोऽहं यामुनेयं नमामि तम्। यतिपरिबृढो यद्गीतानामदर्शेदञ्जसा निगमपरिषन्नेदीयां सन्निरामयमाशयं जननपदवीयातायातश्रमापहरान् धियं जनयतु समेदेव श्रीमान् धनञ्जयसारथिः। अनुचितपदवीभिश्चिन्तयित्वा प्रयातान्यलबलमतिमात्तत्रासचिन्ता विषादैः उपरिषदमुदारामुद्भवन् पाण्डवार्थं शरणमुपगतास्त्रायते शार्ङ्गधन्वा सन्तः सारलिहश्चित्ततमः प्रमथिनीमिमां भजन्तु भगवद्गीता भाष्यतात्पर्यचन्द्रिकाम्। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमद्गीताभाष्यतात्पर्यचन्द्रिकायां द्वितीयोऽध्यायः। तत्र अष्टमनवमश्लोकौ तयोः भाष्यं तात्पर्यचन्द्रिका तत्र धर्माधर्मधिया इत्यस्य अर्थः क्षत्रियाणामित्यादिना उक्तः। तद् धर्मविवरणरूपं तदत्र योग्यम् उद्दिश्य
योग्योद्देशेन प्रवृत्तिर्युज्यते इत्याह पार्थमुद्दिश्य इति। शरणागतं पार्थमुद्दिश्य यः उपदेशाय योग्यः तमुद्दिश्य उपदेशं करोति इत्यर्थः। उपदेशाय अयोग्यो यः कोऽपि भवति तत्कृते क्रियमाणः उपदेशः व्यर्थाय कल्पते। कन्नडभाषायाम् आभाणकोऽस्ति खलु, गोर्कल्ल मेले मळे सुरिदंते सर्वज्ञ। पाषाणोपरि अमृतवर्ष इव इति। तदुपरि वर्षेण किं प्रयोजनं? कृषिक्षेत्रं यत्र अस्ति तत्र वर्षः भवति चेत् तेन प्रयोजनं। पाषाणभूयिष्ठे स्थाने वर्षेण यथा प्रयोजनं नास्ति तथा भवति। अतः योग्यं पार्थमुद्दिश्य इत्यर्थे अत्र पार्थमुद्दिश्य इत्युक्तम्। पार्थमुद्दिश्य कृतं, परन्तु पार्थः व्याजरूपः। उपदेशस्तु लोकाय भवति। शास्त्रम् इदं येनं व्याजं कृत्वा अवतारितम् इत्यर्थः। यथा ब्रह्मविद्यादिषु शिष्यस्य प्रश्नमाधारीकृत्य ऋषिः ब्रह्मविद्यामेव उपदिशति, सा ब्रह्मविद्या सर्वेषाम् उपकाराय कल्पते। तथा इदं शासनरूपं शास्त्रम् एवमेव वर्तितव्यं सर्वैः अपि लोकत्रये इत्येतत् सूचनाय शासनरूपेण विद्यमानम् इदं शास्त्रं पार्थं व्याजीकृत्य उपदिष्टम्। अतः व्याजलाभमात्रेण शास्त्रावतरणं कृतमिति वा भावः। योग्याय उपदेशः योग्यस्य एतस्य अर्जुनस्य व्याजरूपेण उपादाय शास्त्रमेव भगवता श्रीकृष्णेन, तदपि शासनरूपं शास्त्रं। शासनमिति चेत् विधानरूपं शास्त्रं, संविधानरूपं शास्त्रम्, अध्यात्मसंवित् इति आध्यात्मिकसंविधानरूपं शास्त्रं भगवता श्रीकृष्णेन साक्षात् अवतारितम् इति भावः। तत्र आकुलं पार्थमुद्दिश्य इत्यस्य तात्पर्यम् आत्मेत्यादिना सत्त्वेत्यन्तेन उक्तं, मत्वेत्यन्तेन उक्तम्। आकुलं पार्थमुद्दिश्य परमपुरुषः आकुलं व्याकुलम् इत्यर्थः। चिन्ताक्रान्तं किं कर्तव्यथा विमूढमनस्कं तं पार्थम्। तस्य व्याख्यानम् अत्र दर्शयन्ति आचार्याः। किमिति? आत्मयाथात्म्यज्ञानेन युद्धस्य फलाभिसन्धिरहितस्य आत्मप्राप्त्युपायता ज्ञानेन च विना अस्य मोहो न शाम्यतीति मत्वा। अयम् आकुलः। एतस्य कृते मोहः
बन्धुस्नेहेन समुपजातः मोहः व्यवहारमात्रत्वेन व्यपदेशमात्रत्वेन रूपेण विद्यमानेषु बन्धुषु स्नेहः तत्रैव कारुण्यम् तस्मात् समुपजातः मोहः अयं मोहः प्रबलो मोहः लोकेऽपि वयम् आलोकयितुं शक्नुमः बन्धुषु विद्यमानः मोहः न हि कदापि व्यपगच्छति अत्यन्तः प्रबलः मोहः अयम् सः बन्धुरूपेण भवतु उत मा भवतु तथापि आत्मीयता इत्यपेक्षया आस्माकीनता न अपगच्छति तेन कश्चन मोहः भवति तन्मोहाधारेण अप्रामाणिकमपि कार्यं कर्तुं प्रवृत्ताः भवन्ति द्वौ आगतौ सन्दर्शनार्थं तयोर्मध्ये अन्यतरस्य चयनं कर्तव्यं तदवसरे अपि कश्चन मोहः तत्र अज्ञातवृत्त्या प्रामाणिकमपि आक्रम्य कार्यं कारयति अयं हि आत्मीयः आस्माकीनः अतः एतस्य कृते एव अवकाशो भवेदिति अज्ञातभावेनापि तस्य चयनं कुर्वन्ति अथवा अज्ञातभावेनैव तस्य चयनार्थं यादृशः मूलप्रयत्नः भवेत् तथा कुर्वन्ति तादृशः अयं मोहः मोहो अस्ति इत्यपि अस्माभिः अवगन्तुमपि न शक्यते तादृशः मोहः सः अयं मोहः यद् अध्यात्मज्ञानेन विना न शाम्यति यावत्पर्यन्तं वेदान्तादि प्रवचनादिद्वारा सत्संगादिद्वारा कालक्षेपादिद्वारा आत्मतत्त्वज्ञानं न भवति तावत्पर्यन्तं शरीरसम्बन्धेन पाञ्चभौतिकदेहसम्बन्धेन प्राप्तबन्धुस्नेहाधारितः मोहः न व्यपगच्छति अतः तस्यैव उपदेशः अत्र कार्यः तद्वारा एव मोहः शान्तो भवति शान्ते च मोहे कर्मेन्द्रियादिकं ज्ञानेन्द्रियादिकं निखिलमपि स्वकर्तव्ये प्रवर्तयितुम् अयं समर्थो भवति अन्यथा इन्द्रियाणि एव कार्यकराणि न भवन् खलु तत्तादृशः अयं मोहः महावीरः परन्तपः गुडाकेशः अयम् अर्जुनः परमतपस्वी तत्कृते एव मोहः इति चेत् सामान्यजनाः कुत्र अतः स्पष्टयन्ति आकुलः इति भगवता श्रीकृष्णेन उक्तं खलु आकुलं तं पार्थम् आकुलम् इत्यस्य व्याख्यानं कुर्वन्ति उपपादनं कुर्वन्ति अध्यात्मज्ञानेन विना आत्मप्राप्त्युपायता ज्ञानेन अध्यात्मज्ञानं चेत् कोऽर्थः आत्मतत्त्वज्ञानं
आत्मानमेव परमात्मानमेव एषः जीवः शरीरात् सर्वथा भिन्नः प्राप्नुयात्। तदर्थं को हि उपायः? उपायस्तु यः वर्णाश्रमधर्मानुगुणः कर्मविशेषः नित्यनैमित्तिकप्रायश्चित्तादिरूपेण बहुधा परमपुरुषेण वेदेतिहासपुराणादिषु उपपादितः। तत्तादृशे विषये उपायताज्ञानं भवेत्। अतः वर्णानुगुण आश्रमानुगुणः युद्धरूपः कर्मविशेषः स्वस्य कर्तव्यतारूपेण समागतः तेनैव तादृश वर्णाश्रमानुगुणकार्येणैव कर्मणा एव आत्मतत्त्वज्ञानं प्राप्तुं शक्नोति, आत्मानम् अवगन्तुं शक्नोति, परमात्मानम् अवगत्य प्राप्तुं शक्नोति। तदानीमेव इदं शरीरम् आत्मापेक्षया सर्वथा भिन्नः, आत्मा एव परमात्मानमश्नुते। इदं शरीरं तु सर्वथा नश्वरम् अत्रैव व्यपगच्छति। केवलम् अनेन पाञ्चभौतिकेन शरीरेण प्राप्तेन विहितं कर्मादिकमेव अनुष्ठेयम्, ज्ञानादिकमेव अवाप्तव्यम् इति स्फुटरूपेण अवगच्छति चेदेव एतस्य मोहः अपगतो भवति। अतः आकुलं तं पार्थमुद्दिश्य इत्येवं रूपेण श्रीकृष्णेन अभिहितम् इत्यभिप्रायेण तत्र दर्शयन्ति। आत्मनो याथात्म्यं नित्यत्व भगवदधीनत्वादिकम्। आत्मनः याथात्म्यज्ञानं नाम किम्? अयमात्मा नित्यः, एतत् शरीरमनित्यं पाञ्चभौतिकं। यच्च शरीरं बन्धुस्नेहस्य कृते कारणं, बन्धुस्नेहः शुद्ध आत्मस्वरूपे नास्ति। बन्धुस्नेहः एतत् पाञ्चभौतिकदेहसम्बन्धेन समागतः। तत्तादृशदेहसम्बन्धेन समुपजातः मोहः यो वर्तते, सः मोहः एव चित्ते व्याकुलतायाः कृते कारणं वर्तते इति तु एषः अवगच्छेत्। अयमात्मा नित्यः, नित्योऽयमात्मा जीवः परमपुरुषस्य अधीनः सर्वथा पूर्णरूपेण। यतोहि चिदचिदात्मकः सम्पूर्णः प्रपञ्चः परमपुरुषाधीनः, तदत्र चिद्रूपेण विद्यमानः जीवः अपि भगवदधीनः। तस्य एतस्य जीवस्य सर्वथा भिन्नरूपेण भगवदधीनत्वेन रूपेण अवगच्छति चेदेव आत्मतत्त्वविषयकं ज्ञानं तत् याथात्म्यज्ञानम्। अतः स्पष्टयन्ति आत्मनो याथात्म्यं नाम नित्यत्व भगवदनि अधीनत्वादिकम्। न हि प्रपश्यामि इत्यादिकं वदतो अस्य अयमेव शोकनिरासोपायः इति भावः। सः अर्जुनः न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नवृद्धं
राज्यं सुराणामपि चाधिपत्यम्। देवलोक आधिपत्य रूपं प्राप्तं चेदपि इदं असपत्नमृद्धं राज्यं मत्कृते किं कार्याय। अतः इदम् अहं शोकम् अपनुद्यादिति न हि पश्यामि। एतादृशस्य अस्य शोकस्य निवारणं परिपूर्तिः भवति इति तु न पश्यामि इति न प्रपश्यामि। सर्वथा न पश्यामि इत्यतः न हि यतः न प्रपश्यामि। एवं रूपेण वदति खलु सः अर्जुनः। तत्तादृशस्य कृते प्रबलमोहेन विद्यमानस्य कृते तदपेक्षयापि प्रबलो मोहः अस्माकं सर्वेषां सामान्यजनानां कृते वर्तते एव। सः मोहः तादृशः गाढः इति अवगमनमस्मत्कृते भवेत्। अतः दर्शयन्ति। एतत् इन्द्रियाणाम् उच्छोषणरूपम् उच्छोकरूपं शोकम् उच्छोषणरूपं शोकं न अपनुद्यात् मम अपनुद्यात् इति न पश्यामि। ईदृशः शोकविशेषः मत्तः व्यपगच्छेत् इति न पश्यामि। यद्यपि सुराणाम् आधिपत्यरूपं सुखं प्राप्यते तथापि इदं शोकं तु मम अपगच्छेत् इति न पश्यामि। युद्धं करोमि कृत्वा भवदुक्तरीत्या त्रैलोक्यविजयरूपरूपेण त्रिलोकाधिपत्यं प्राप्नोमि। सुराणामाधिपत्यमपि मदधीनं भवति। इन्द्रादयोऽपि देवलोके विद्यमानाः अपि मदधीनाः। अतः सुराधिपत्यमपि मदीयमभूत्। तादृशं सुखम् अहं यद्यपि प्राप्नोमि परन्तु बान्धवाः न सन्ति, पुत्रपौत्रादयः न सन्ति। अतः मम पुत्रपौत्रादि बन्धुबान्धवादि राहित्यात् विनाशात् समुत्पन्नः यः अयं शोकः वर्तते स च शोकः मम अपनुद्यादिति न पश्यामि इति स्फुटरूपेण उपपादयति खलु। तादृशः अयं मोहः। अतः स्पष्टयन्ति न हि प्रपश्यामि इत्यादिकं वदतः कस्य अर्जुनस्य अस्य अयमेव शोकनिरासोपायः। अध्यात्मज्ञानोपदेशः एव शोकनिरासोपायः। तद्विना अन्यः मार्गः एव नास्ति। लोके ये परं तादृशमोहेन सम्मूढाः सन्तः पूर्णरूपेण त्रस्ताः भवन्ति तत्तादृशानां कृतेपि अयमेव उपायः। मन्दं मन्दं सत्सङ्गे आगच्छन्ति चेत् अतएव सत्सङ्गः इत्याकारकः आबाल्यात् प्रवृद्धः भवेत्।
आसेतु हिमाचलं सर्वत्रापि सर्वदा सत्संगः प्रवर्तते, सत्संगप्रवृत्तिः भवेत्। सः एक एव उपायः, तद्विना अन्यः उपायः एव नास्ति। अध्यात्मज्ञानेन विना अयं मोहः प्रबलः मोहः न शान्तो भवति, न हि उपशान्तो भवति। तादृशस्य एतस्य अर्जुनस्य वार्थस्य कृतमित्यस्य केनेत्याकाङ्क्षायाः शास्त्रावतरणं कृतं। केन कृतं शास्त्रावतरणम्? एतद्वाक्यं तु यामुनाचार्याणां पार्थं प्रपन्नमुद्दिश्य शास्त्रावतरणं कृतम्। यतोहि पूर्वाचार्यैरुपदिष्टक्रमेणैव व्याख्यानादिकं कुर्वन्ति भाष्यकाराः। स एव तमेव मार्गमनुसृत्य उपपादयन्ति इत्यपि दर्शयन्ति। अस्मत्कृते साक्षात्कारं कारयन्ति तात्पर्यचन्द्रिकाकारः श्रीमद्वेदान्तदेशिकः। कृतमित्यस्य शास्त्रावतरणं कृतं, केन कृतम् इत्याकाङ्क्षायाः प्रबन्धकर्तृभूतव्यासादिशङ्काव्यावर्तनाय उक्तं भगवता परमपुरुषेण इति। पार्थं प्रपन्नमुद्दिश्य केन शास्त्रावतरणं कृतं? किं व्यासादिना कृतं वा? यद्यपि व्यासेनैव श्रीमन्महाभारतम् आरचितम् उपदिष्टं, तत्रैव श्रीमद्भगवद्गीता आयाति, परन्तु रचनाविशेषः तस्य न। सः केवलं तत् साक्षात्कृत्य उपदिश्य लेखापयति। अतः केन इदं शास्त्रावतरणं कृतमिति चेत् व्यासेन न हि अन्येन केनापि महर्षिणा, अपि तु साक्षात् भगवता परमपुरुषेण। शास्त्रावतरणं भगवता परमपुरुषेण कृतम्। अनेन पदद्वयेन शास्त्रप्रामाण्याद्युपयुक्तम् उभयलिङ्गत्वादिकमभिप्रेतम्। शास्त्रप्रामाण्याद्युपयुक्तम् उभयलिङ्गत्वादिकम्। इदं शास्त्रं गीताशास्त्रं परमं प्रमाणं व्यासेन उक्तमिति दृष्ट्या न। व्यासः सः भगवतः अवताररूपेणैव समागत्य ग्रन्थरूपेण आविष्कारमकरोत्, परन्तु अयम् उपदेशः साक्षात् भगवतः श्रीकृष्णस्यैव भगवता परमपुरुषेण इत्युक्तत्वात् अयं परमपुरुषः अखिलहेयप्रत्यनीकः समस्तकल्याणगुणाकरः तत्तादृशेन अवतारितम्। अतः तस्मिन् यथा कल्याणगुणविशेषो भवति, दोषप्रत्यनीकत्वं भवति, दोष असंस्पर्शत्वं भवति, तद्वत् तदीयवाणीविलासरूपभगवद्गीतायां तत्स्वरूपरूपेणैव विद्यमानवाणीविलासरूप गीतायामपि उपदेशे अपि कल्याणगुणाः एव भवन्ति, दोषः तु सर्वथा न भवति। अतः उभयलिङ्गत्वमपि तस्मिन् ऊहितं चिन्तितम् इत्यभिप्रायः।
उपदेशः सर्वथा तथा भवेत् खलु। उपदेशे दोषो न भवेत्, उपदेशे गुणाः भवेयुः। भगवता परमपुरुषेण उक्तं तस्मिन्नेव दोषो नास्ति, तस्मिन्नेव गुणाः एव विलसन्ति। तर्हि तद्वाणीविलासे अपि सः वाणीविलासः अन्यः कोऽपि न, तत्स्वरूपरूपेणैव विद्यमानः स एव वाणीविलासरूपेण वर्तते, श्रीमद्भगवद्गीतारूपेण वर्तते, स्वकीय उपदेशवचोरूपेण वर्तते। अतः तत्रापि उभयलिङ्गत्वम् इत्याकारकम् अभिप्रेतम्। दोषराहित्यं गुणगणमण्डितत्वं तत्र निरूपितम् इत्यभिप्रायः। कियत्पर्यन्तं चिन्तयन्ति एते पश्यन्तु। अनेन पदद्वयेन भगवता परमपुरुषेण इति पदद्वयेन केवलं परमपुरुषः इत्यपि नोक्तः, केवलं भगवान् इत्यपि नोक्तः। एतत् पदद्वयेन अयं श्रीकृष्णः अन्यः कोऽपि नास्ति, दोषरहितः गुणगणमण्डितः इति तादृशम् उभयलिङ्गत्वमपि तस्मिन् अभिप्रेतम्। अन्यपरशास्त्रान्तरव्युदासाय अध्यात्मेति विशेषितम्। शास्त्राणि तु बहूनि वर्तन्ते, अन्यान्यानि साक्षात् आत्मतत्त्वसम्बद्धमेव इदं शास्त्रम्। कदाचित् अत्र निरूप्यमाणविषयेषु बहुत्र सांख्यतत्त्वादीनां निरूपणमागच्छति, कुत्रचित् कर्मविशेषस्यैव प्राधान्यमुपपाद्य तदाधारेण कर्मणां प्राधान्यप्रतिपादनेन कर्मशास्त्रमित्येवं रूपेण भानं भवति। कुत्रचित् उपपादनकौशल्यम् आलोकयामः चेत् कुशलतापूर्वकं तर्कमण्डनादिकम् आलोक्य तदेव वा अस्य विषयः इत्येवं रूपेण भाति। परन्तु तत्सर्वम् अङ्गोपाङ्गरूपेण कदाचित् उपपादितं स्यात्, मुख्यं तु आत्मतत्त्वप्रतिपादनमेव। अतः आत्मानमेव अधिकृत्य प्रवृत्तम् इदं शास्त्रं परमपुरुषः अवतारयामास। अतः स्पष्टयन्ति अध्यात्मशास्त्रावतरणं कृतम्। शास्त्रान्तरं कदाचित् मनसि विचिन्तितं भवेत्, कुत्रचित् धर्मशास्त्रभ्रान्तिः अपि भवति। धर्माः एव उच्यन्ते, अतः कदाचित् तत् स्यात् इत्येवं रूपेण भ्रान्तिरपि भवति। तत्सर्वव्युदासाय शास्त्रान्तरप्रतीति व्युदासाय निरासाय शास्त्रावतरणम् इत्यत्र अध्यात्म इत्याकारकविशेषणं योजितं। सामान्यं शास्त्रं न, अध्यात्मशास्त्रं, तस्य अवतरणं कृतं। केन? भगवता परमपुरुषेण। अस्य अर्थस्य साम्प्रदायिकत्वाय आह तदुक्तमिति। अयम् अर्थः यः भाष्यकारैः उपपादितः सः सत्सम्प्रदाये समागतः, पूर्वाचार्यैः सर्वैः अपि अनूद्य उपपादितम्, अनुभवपुरस्सरम् उपपादितम्। अतः तदुक्तं कैः? यामुनाचार्यैः। अस्थानस्नेहकारुण्यधर्माधर्मधियाकुलं पार्थं प्रपन्नमुद्दिश्य शास्त्रावतरणं कृतम्। प्रत्यध्यायं संग्रहश्लोकैः अर्थभेदे अभिधीयमाने अपि इतः पूर्वस्य द्वितीयाध्यायैकदेशस्यापि शास्त्रोपोद्घातत्वम्।
अत्र वस्तुतः शास्त्रावतरणस्य अध्यायः इति चेत् प्रथमाध्यायः, परन्तु तत्रैव सूचनापि दीयते अयञ्च अध्यायः यदि पश्यामः चेत् यत् सांख्ययोगशास्त्रं सांख्ययोगरूपः अयमध्यायः, तथापि एतावत्पर्यन्तं विद्यमानाः ये श्लोकाः वर्तन्ते तत्रापि शास्त्रस्य अवतरणं कृतम् इत्यभिप्रायेणैव अत्र एतादृशस्य भाष्यस्य व्याख्यानावसरे शास्त्रावतरणं कृतम् इत्येवं रूपेण उपपादयन्ति। नाम कोऽर्थः, यामुनाचार्याणां मनसि अपि प्रथमाध्यायः एव शास्त्रावतरणाध्यायः इत्येवं रूपेण नास्ति, द्वितीयाध्यायेपि संगतिश्लोकरूपेण विद्यमानेष्वपि एतेषु द्वादशावधिश्लोकेषु न त्वेवाहन्नातुजासम् इत्येतावत्पर्यन्तेषु श्लोकेषु नाम 11 श्लोकेषु अपि शास्त्रस्य अवतरणमेव कारितम् इति ज्ञापयितुं शास्त्रावतरणं कृतम् इत्येवं रूपेण अत्र उक्त्वा अत्रैव स्वधर्मज्ञानवैराग्य अस्थानस्नेहकारुण्य इत्यादि तदीय श्लोकस्य उद्धरणमपि आचार्यैः कृतम् इत्यभिप्रायः। अतः दर्शयन्ति प्रत्यध्यायं संग्रहश्लोकैः अर्थभेदे अभिधीयमाने अपि प्रत्यध्यायस्य संग्रहश्लोकमपि दर्शयन्ति, तस्य अभिधीयमानः अर्थः कः इत्यपि वदन्ति। तेन शास्त्रावतरणं कृतमिति तु पूर्वाध्यायस्यैव भवेत् खलु, अत्र उद्धरणं तस्य श्लोकस्य किमर्थम् अभूत् इति चेत् एतस्मिन् अध्याये अपि 11 श्लोकपर्यन्तेष्वपि शास्त्रावतरणस्य वार्ता एव प्रवर्तते। शास्त्रावतरणस्य वार्ता अग्रिम द्वितीयाध्याये प्रतिपाद्यमान अर्थस्य संगतिरूपेण उपपाद्यते। अतः शास्त्रावतरणम् एतावत्पर्यन्तमपि भवति इति ज्ञापयितुमेव। अतः इतः पूर्वस्य द्वितीयाध्याय एकदेशस्य शास्त्रोपोद्घातत्वम्। एतद्द्वितीयाध्यायस्य यदि एकदेशोऽपि शास्त्रोपोद्घातरूपेणैव भवति, अतः परस्यैव शास्त्ररूपत्वम्। एतदनन्तरमेव तमुवाच हृषीकेशं प्रहसन्निव भारत, तमुवाच हृषीकेशः प्रहसन्निव भारत, सेनयोरुभयोर्मध्ये सीदमानमिदं वचः, अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे, गतासु न गतासूंश्च नानुशोचन्ति पंडिताः। न त्वेवाहम् इत्यपि वक्तव्यं, तत्पूर्वं तत्कृते उपपादयति। भवताम् उपपादनं पश्यामः चेत् प्रज्ञावादः प्रकर्षधीमान् प्रतिभाशाली अत्युत्तमः ज्ञानी तस्य वादः उपदेशः इव भाति, परन्तु भवदीय उपपादने युक्तियुक्त उपपादने वस्तुतः किमपि सारं नास्ति। अतः प्रज्ञावादांश्च भाषसे। पंडिताः ये परं प्राणवन्तः चेतनाः, ये च परम् अप्राणवन्तः चेतनरूपेण विद्यमानाः, मरणशय्यायां विद्यमानाः,
तयोः द्वयोः विषये अपि न चिन्तयन्ति। चेतनाचेतनविषयकचिन्तनं पंडिताः न कुर्वन्ति। अयं चेतनः जीवः, इदम् अचेतनं पाञ्चभौतिकं शरीरं तयोर्विषये एवं रूपेण चिन्तनं कृत्वा मोहिताः न भवन्ति। भवान् मोहितो भूत्वा प्रज्ञावादं कुर्वन् वर्तते यच्च युक्तं न। अतः अध्यात्मशास्त्रस्यैव साक्षात् उपदेशार्थं प्रवृत्तो भवति, न त्वेवाहं न तु जान इत्यादि। अतः अत्र दर्शयन्ति। अतः परस्य शास्त्ररूपत्वं च विवेक्तुम् उक्तम् अस्थानेत्यादिना संग्रहश्लोकेन अनिर्दिष्टप्रथमाध्यायेन एतावत् संगृहीतम्। अनिर्दिष्टप्रथमाध्यायेन, अत्र प्रथमाध्यायः इत्येवं रूपेण निर्देशः न कृतः। तादृशैः एतैः श्लोकैः अपि शास्त्रावतरणमेव संगृह्य उपपादितम्। महर्षिस्तु कथावान्तरसंगत्या तथा इत्यादिकं द्वितीयेऽध्याये न्यवीविशत्। इदमपि सूचितं तन्मोहशान्तये इति द्वितीयाध्यायफलं संगृह्णद्भिः। ततश्च अस्थानस्नेहाद्याकुलत्वं प्रथमाध्यायार्थः सविशेष एवात्र संगत्यर्थमनूदित इत्यपि दर्शितं भवति। अस्तु, अग्रिमे वर्गे आलोकयामः। महर्षिस्तु इत्यादिना अग्रिमे वर्गे आलोकयामः। श्रीमते रामानुजाय नमः।